श्री दत्तात्रेय वज्रकवचम्। ऋषयः ऊचुः कथं संकल्पसिद्धिः स्वाद्वेद्व्यास कलौ युगे धर्मार्थकाममोक्षाणां साधनं किमुदाह्यतं। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं संकल्पसाधनं सकृद्दच्चारमात्रेण भोगमोक्षप्रदायकं गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते दिव्यमहारत्न हेममण्डप्रमध्यकं रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्बोजं शङ्करं प्राह पार्वती। श्रीदेवी उवाच देवदेव महादेव लोकशङ्कर शङ्कर मन्नजालानि सर्वाणि यन्त्रजालानि कृत्स्रशः तन्त्रजालान्यनेकानि मया त्वत्तः श्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम् इत्युदीरिततमाकन्यः पार्वत्याः परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत मयेदानीं त्वया सार्धं वृषमारुह गम्यते इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन् क्वचित् विन्ध्याचलप्रान्ते महारण्ये सुदर्गमे तत्र व्याहुर्मायान्तं बिल्लं परशुधारिणं वध्यमानं महाव्याघ्रं नखद्रष्टाम्बिरावृतम् अतीव चित्रचारित्र्यं व्रजकाय समायुतम् अप्रयत्नमनायासामखिन्नं सुखमास्थितं पलायन्तं मृगं पश्चाद्वाद्यो भीत्या पलायतः एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करं। श्रीपार्वती उवाच किमाश्चर्यम् अग्रे शम्भो निरीक्ष्यताम् इत्युक्तः स ततः शम्भुर्दृष्ट्वा प्राह पुराणवित्। श्रीशङ्कर उवाच गौरी वक्ष्यामि ते चित्रमावाङ्कन सगोचरम् अदृष्टपूर्वमस्माभिर्नास्ति किञ्चिन्न कुत्रचित् मया सम्यक् समासेन वक्ष्यते शृणु पार्वती। अयं दूरश्रवा नाम बिल्लः परमात्मिकः समित्कुशप्रसूनानि कन्दमूलफलादिकं प्रत्यहं विपिनं गत्वा समादाय प्रयासतः प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनः। दलादनो महायोगी वसन्नेव निजाश्रमे कदाचित् स्मरत् सिद्धं दत्तात्रेयं दिगम्बरं दत्तात्रेयः स्मतुर्ग्रामी चेतिहासं परीक्षितं तत्क्षणात् सोऽपि योगीन्द्रौ दत्तात्रेयः समुस्थितः तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः सम्पूज्याग्रे विषीदन्तं दत्तात्रेयमुवाच तम् मयोपहूतः सम्प्राप्तो दत्तात्रेयमहामुने स्मर्तृगामी त्वमित्येतत् किं वदन्ति परीक्षितुं मयाद्य संस्मृतोऽसि त्वमपराधं क्षमस्व मे। दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी अभृक्तया वा सुभक्त्या वा यः स्मरेन्नाम नन्यदीः तदानीं तमुपागम्य ददामि तदभीष्मिस्तं। दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरं यदिष्टं तदृष्णीष्वं त्वं यत् प्राप्तोऽहं त्वया स्मृतः। दत्तात्रेयं मुनिं प्राह मया किमपि नोच्यते त्वच्चित्ते यत् स्थितं तन्मे प्रयच्छ मुनि पुङ्गव। श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाणेत्य वदन्मुनिं ततेत्यङ्गीकृतवते दलादमुनये मुनिः स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरं न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेय वज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्ऋषिः अनुष्टुप्छन्दः। श्रीदत्तात्रेयो देवता द्रां आं शक्तिं ॐ ॐ कीलकम् ॐ आत्मने नमः ॐ द्रीं मनसे नमः ॐ आं द्रीं श्रीं सौः ॐ क्लां क्लीं कूं कैं कौं क्लः। श्री दत्तात्रेय प्रसाद सिद्धार्थे जपे विनियोगः।
करन्यासः ॐ द्राम् अङ्गुष्ठाभ्यां नमः ॐ द्रीं तर्जनीभ्यां नमः ॐ द्रूं मध्यमाभ्यां नमः ॐ द्रैं अनामिकाभ्यां नमः ॐ द्रौं कनिष्ठिकाभ्यां नमः ॐ द्रं करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः ॐ द्रां हृदयाय नमः ॐ द्रीं शिरसे स्वाहा ॐ द्रुं शिखायै वषट् ॐ द्रैं कवचाय हम् ॐ द्रौं नेत्रत्रयाय वौषट् ॐ द्रम् अस्राय फट् ॐ भूर्भुवस्सुव रोमेति दिग्बन्धः ध्यानं जगदक्कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्रह पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्तिमुक्तिप्रदायकः वाराणसीपुरस्रायी कोल्हापुरजपादरः माहुरीपुरबीचाशी सहस्रायी दिगम्बरः इन्द्रनीलः समाकारः चन्द्रक्रान्तिसमद्युतिः वैडूर्यसन्दृशस्फूर्तिः चलत् किञ्चिटदारः स्निग्धदावल्ययुक्ताक्षोत्यन्तनीलकनीनिकः भ्रूवक्षः स्म सुनीलाङ्कः शशाङ्कसदृशाननः हासनिर्जितनिहारः कण्ठनिर्जितकम्बुकः मांसलांसो दीर्घबाहु पाणिनिर्जितपल्लवः विशालपीनवच्चाश्च ताम्रबार्निर्दलोदरः पृथुलश्रोणिललितो विशालजगनस्थलः रम्भास्तम्भोपमानोरुः जानुपूर्वेकजङ्गकः गूढगुल्फकर्मपृष्ठो लसत्वादो परिस्थलः रक्तारविन्दसदृशरमणीयपदाधरः चमाम्बरधरो योगी स्मर्तुगामी क्षणे क्षणे ज्ञानोपदेशनिरतो विपद्वर्णदीक्षितः सिद्धासनसमासीन ऋजुकायो हसन्मुखः वामहस्तेन वरदो दक्षिणेनाभयङ्करः बालोन्मत्तपिशाचिभिः क्वचित् युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः स्वरूपी सवदाता सवगः सर्वकामदः भस्मोद्धूलितसर्वाङ्गो महापातकनाशनः मुक्तिप्रदो मुक्तिदाता जीवन्मुखो मुक्तो न संशयः एवं ज्ञात्वा नन्यचित्तो मद्वज्रकवचं पठेत् मामेव पश्यन् सर्वत्र समाया सह सञ्चरेत् दिगम्बरं भस्मसुगन्धलेपनं चक्रं त्रिशूलं डमरुं गदायुधं पद्मासनं योगिमुनीन्द्रवन्दितं दत्तोति नाम स्मरणेन नित्यं पंचोपचारपूजा ॐ लं पृथिवी तत्त्वात्मने श्रीदत्तात्रेयाय नमः गन्धं परिकल्पयामि ॐ आकाशतत्त्वात्मने श्रीदत्तात्रेयाय नमः पुष्पं परिकल्पयामि ॐ यं वायुतत्त्वात्मने श्रीदत्तात्रेयाय नमः धूपं परिकल्पयामि ॐ रं वह्नितत्त्वात्मने श्रीदत्तात्रेयाय नमः दीपं परिकल्पयामि ॐ वं अमृततत्त्वात्मने श्रीदत्तात्रेयाय नमः अमृतनैवेद्यं परिकल्पयामि ॐ सं सर्वतात्मने श्रीदत्तात्रेयाय नमः ताम्बूलादि सर्वोपचारान् परिकल्पयामि अथ वज्रकवचम् सिद्धासनसमासीन ऊरु सिद्धेश्वरोऽवतु वादिशान्तचतुष्पत्रसरोरुह निबोधकः मूलाधारं महीरूपो रक्षदाद्वीर्यनिग्रही पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्गे पात्ववधूतेन्द्रः पात्वङ्घ्रितीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमान्यवतु केशवः चमः चर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मांसं मांसकरः पातु मञ्जां मज्जात्मकोऽवतु अस्ति निस्तिरदीः पायान्मेदां वेदाः प्रपालयेत् शत्रुं सुखकरं करः पातु चित्तं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं ऋषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः बन्धून् बन्धुत्तमः पायाच्चरुभ्यः पातु शत्रुजित् गृहारामधनक्षेत्रपुत्रादीन् शङ्करोऽवतु भार्यां प्रकृतिवित् पातु पश्चादीन् पातु शाङ्गभृत् प्राणान् पातु प्रधानज्ञो भक्ष्यादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु प्रात्याग्रेयां मकात्मकः यां यां धर्मात्मकः पातु नैऋत्यां सर्ववैरिह्यत् वराह पातु वारुण्यां वायव्यां प्राणदोवतु कौबेर्यां धनदः पातु प्रात्वेषाण्यां महागुरुः
ऊर्ध्वं पातु महासिद्धः पात्वद्दस्ताज्जटाधरः रक्षाहीनं तु यत्स्थानं रक्षत्वादिमुनीश्वरः। ॐ दत्तात्रेयाय शिरः पातु सहस्राग्नेषु संस्थितः फालं पात्वानसूयेयः चन्द्रमण्डलमध्यगः कूचं मनोमयः पातु हंसं विद्वलपद्मभूः ज्योतिरूपोक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्नां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्ववित् सर्वात्मा षोडशाराञ्जस्थितः स्वात्मावदात्कलं स्कन्दो चन्द्रानुजः पातु भुजौ पातु कृतादिभूः जतृणी शत्रुजित् पातु पातु वक्षस्थलं हरिः कादिष्टान्तद्वादशारपद्मगो मरुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववती पातु पार्श्वस्थितः स्मृतः हठयोगादियोगज्ञः कृच्छिं पातु कृपानिधिः डकारादि फकारान्त दशारसरसीरुहे नाभिस्थले वर्तमानो नाभिं बह्यात्मकोऽवतु वह्नितत्त्वमयो योगी रक्षतान्मणिपूरकं कटिं कटिस्थब्रह्माण्ड वासुदेवात्मकोऽवतु वकारादिलकारान्त षट्त्राम्बुज बोधकः जलतत्त्वमयो योगी स्वादिष्ठानं ममावतु। करन्यासः ॐ द्रां अंगुष्ठाभ्यां नमः ॐ द्रीं तर्जनीभ्यां नमः ॐ द्रूं मध्यमाभ्यां नमः ॐ द्रैं अनामिकाभ्यां नमः ॐ द्रौं कनिष्ठिकाभ्यां नमः ॐ द्रः करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः ॐ द्रां हृदयाय नमः ॐ द्रीं शिरसे स्वाहा ॐ द्रौं शिखायै वषट् ॐ द्रैं कवचाय हुं ॐ द्रौं नेत्रत्रयाय वौषट् ॐ द्रः अस्राय फट् ॐ भूव सुवरोमेति दिग्विमोकः एतन्मे वज्रकवचं यः पठेत् शृणुयादपि वज्रकायाश्चिरजीवी दत्तात्रेयो हमब्रुवं त्यागी भोगी महायोगी सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तोऽवर्तते युक्त्वा तदर्थे योगी दत्तात्रेयो दिगम्बरः दलादनोऽपि तज्जस्त्वा जीवन्मुक्तः स वर्तते बिल्लो दूरश्रवा नाम तदानीं श्रुतवानिदं सकृच्छवानमात्रेण व्रजाङ्गो भवदप्यसौ इत्येतत् वज्रकवचं दत्तात्रेयस्य योगिनः श्रुत्वा शेषं शम्भुमुखात् पुनरप्याह पार्वती श्रीपार्वती उवाच एतत् कवचमाहात्म्यं वद विस्तरतो मम कुत्र केन कदा जाप्यं कियञ्जाप्यं कथम् उवाच शम्भुस्तत्सर्वं पार्वत्या विनयोदितं श्रीपरमेश्वर उवाच शृणु पार्वती वक्ष्यामि समाहितमनाविलं धर्मार्थकाममोक्षणामिदमेव परायणं हस्त्यश्वर तपादाति सर्वैश्वर्यप्रदायकं पुत्रमिलकलद्राति सर्वसन्तोषसाधनं वेदशास्त्रदिविद्यानां विद्यानं परमं हि तत् संगीतं शास्त्रसाहित्यं सत्कवित्वविदायकं बुद्धिविद्यास्मृतिप्रज्ञामति प्रौढिप्रदायकं सर्वसन्तोषकरणं सर्वदुःखनिवारणं शत्रुसंहारकं शीघ्रं यशकीर्तिविवर्धनम् अष्टसङ्ख्या महारोगाः सन्निपाताश्रयोदश षण्णवत्याक्षिरोगाञ्च विंशतिर्मेहरोगकाः अष्टादश तु कुष्ठानि गुल्मान्यष्टविधान्यपि अशीतिर्वातरोगाश्च चत्वारिंशत्तु पैतिकाः विंशतिः श्लेष्मरोगाश्च क्षयचातुर्थिकादयः मन्त्रयन्न कुयोगाद्याः कल्पतनादिनिर्मिताः ब्रह्मराक्षसवेतालकूष्माण्डादिग्रहोद्भवाः सङ्गजादेशकालास्तास्ता पत्रयसमुत्थिताः नवग्रहसमुद्भूता महापातकसम्भवाः सर्वे रोगाः प्रणश्यन्ति सहस्रावर्तनाध्रुवम् अयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् अयुतद्वितया वृत्त्या ह्यपमृत्युजयो भवेत् अयुतत्रितया चैव केचरत्वं प्रजायते सहस्रायुतदवाक् सवकार्याणि साधयेत् लक्षावृत्त्या सर्वसिद्धिर्भवत्येव न संशयः विषवृक्षस्य मूलेषु तिष्ठन् वै दक्षिणामुखः कुरुते मासमात्रेण वैरिणं विकलेन्द्रियम् औदुम्बरतरोर्मूले
वृद्धिकामे न जाप्यते वृक्षमूले श्रीकामे तिन्त्रिणी शान्तिकर्मणि ओजस्कामोऽश्वत्थमूले श्रीकामैः सहकारके ज्ञानार्ति तुलसीमूले गर्भगेहे सुतार्दिभिः धनार्तिभिस्तु सुक्षेत्रे पशुकामेस्तु गोष्ठके देवालये सर्वकामैस्तत्काले सर्वदर्शितं नाभिमन्त्रजाले स्थित्वा भानुमालोक्य यो जपेत् युद्धे वा शास्त्रवादे वा सहस्रेण जयो भवेत् कण्ठमात्रे जले स्थित्वा यो रात्रौ कवचं पठेत् ज्वरापस्मारकृष्टादि तापज्वरनिवारणं यत्र यत् स्यात् स्थिरं यद्यत् प्रसन्नं तन्निवर्तते तेन तत्र हि जाप्तव्यं ततः सिद्धिर्भवेत् ब्रुवम् इत्युक्तवान् शिवो गौर्वे रहस्य परमं शुभं यः पठेत् वज्रकवचं दत्तात्रेयसमो भवेत् एवं शिवेन कथितं हिमवत्सुतायै प्रोक्तं दलादमुनये त्रिसुतेन पूर्वं यः कोऽपि वज्रकवचं पठितिह लोके दपोतमश्चरति योगी वरश्चिरायुः इति श्रीरुद्रयामले हिमवत्खण्डे मन्त्रशास्त्रे उमामहेश्वरसंवादे श्रीदत्तात्रेय वज्रकवचस्तोत्रं सम्पूर्णम्।